रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्गृहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः श्वानेभ्यो मृगायोभ्यश्च वो नमः नमः श्वभ्यः श्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्पकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मेढुष्टमाय च कुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च परिकीयसे च नमो वृद्धाय च सवृद्धे च नमो ग्र्याय च प्रथमाय च नमः आशवे चार्जिराय च नमः शीघ्राय च शीघ्राय च नमः ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्विप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुध्न्याय च नमः सोभ्याय च प्रतिसज्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च